चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं। यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद् भक्तिमान् नरः। तस्य देहं च गेहं च। स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। चिन्तितार्थं प्रदस्त्वं हि सततं हि मोदकप्रियः। इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति।